अष्टचत्वारिंशह सर्गह अष्टवांश निहतम दृष्वा लक्ष्मण च महाबल विलला सीता करुण शोक कर्षिता ऊचुर्लाक्षणिका ये म

तेद्य सर्वे हते रामे ज्ञानिनो नृतवादिनः उचु संश्रवणे ये मां द्विजा कार्ति कार्तान्तिका शुभां तेद्य सर्वे हते रामे ज्ञानिनो नृतवादिनः इमानि खलु पद्मानि पादयोर्वै कुलस्त्रियः अचि अचि आदिराज्ये विशिष्यन्ते नरेन्द्रैः पतिभिः सह वैधव्यं यान्ति यैर्नार्यो लक्षणैर्भाग्यदुर्लभाः नात्मन नात्मनस्थानि पश्यामि पश्यन्ति हत लक्षणाम् सत्यना पदमा स्त्रीण मुक्ता लक्षण तान्य निहंत निहंते रातथाति मे केशा सूक्ष्म सामने सम्हते मम वृत्ते चा चारोम मके जंघे दंताशा विरला मम शे ने कौ पाद गुल्पाऊसौ नुवृत्तनखा स्निग्धा समाशाङ्गुलयो मम स्तनौ च विरलौ पीनौ मामकौ मग्नोचु

मंदस्ंदस्मते चंक कन्या लाक्ष लक्षनि, लाक्षणिक विदु ब्राह्मणे मे ब्राह्मण पति सहताकुशक् तत्सव वितति शोधयित्वा जनस्थानं प्रवृत्तिसुमलं सुपल प्रवृत्तिमुपलभ्य च तीर्त्वा सागरमक्षोभ्यं भ्रातरौ ग्री हतौ भ्रातरौ गोष्पदे हतौ तीर्त्वा सागरमक्षोभ्यं भ्रातरौ गोष्पदे हतौ ननु वारुणमाग्नेयम् मैन्द्रं वायस्यमेव च अस्त्रं ब्रह्मशिरश्चैव राघवौ प्रत्ययद्यत अदृश्यमानेन रणे मायया वासवोपमौ मम नाथावनाथाय निहतौ रामलक्ष्मणौ न हि दृष्टिपथं प्राप्य राघवस्य रणे रिपुः जीवन्प्रतिनिवर्तेन यद्यपि स्यान्मनोजवहम् न काल्य न नकाल बारोस्ती कृतांतुर्जय यम सह भ्रात्र शेते युधि पाति न शोचा तथा च महारथम नात्मा जननी चापि यथाश्रूं तपस्विनी सा तो नि

जीवतो देवी भ्रातरौ रामलक्ष्मणौ नहि कोपपरीतानि हर्षपर्युत्सुका उत्सुकानि च भवन्ति युधियो धानां मुखानि निहते पतौ इदं विमानं वै पुष्पकं नाम नामतः दिव्यं त्वां धारये नेदम् यद्येतौ रा गतजीवितो हतवीरप्रधाना हि गोतो गतोत्साह निरुहि निरुध्या, निरुद्यमा सेना भ्रमतिसङ्ख्येषु हतकर्णेव नौर्जले इं पुनर संभ्राता निरुद्विघ्न तपस्वी सेना रक्षति का कुत्स्थ तो मैया प्रीत निवेदित सांव सुविश्रद सुविश्रद्धा अहतो पश्य का कुत्स्थ तो स्नेह देत ब्रवीमि ते अनृतम नोक्त पूर्व च परित्र सुखशीलत्वात् प्रविष्टासि मनो मम नेमौ वा शक्यौ रणे जेतुं सेन्द्रैरपि सुरासुरैः तादृशं दर्शनं दृष्ट्वा मया चोदीरितं तव इदं तु सुमहच्छित्रं शरैः पश्य स्वमैथिली विसंज्ञौ पतिता वेतौ नैव लक्ष्मीर्विमुञ्चति प्रायेण गतसत्त्वानां पुरुषाणां गतायुषां दृश्यमानेषु वक्त्रेषु परं भवति वैकृतम् त्यजशो कम च दुखम च मोहम च जनकात्मजे राम लक्ष्मण योर अर्थे नाद्य शक्यम जीवितुम श्रुत्वा तु वचनम तस्या सीता सुर सुतोपमा मा, सु, सु, सुतो मा मेव मस्वित मस्तिवतम् एव मैथिलीं विमानं पुष्पकं तत्तु सन्निवर्त्य मनोजवं दीना त्रिजटया सीता लङ्कामेव ततस्त्रिजटया सार्धं पुष्पकादा पुष्पकादवरुह्यम वरुह्य सा अशोकवनिकामेव राक्षसीभिः प्रवेशितां प्रविश्य सीता बहुवृक्षखण्डां तां राक्षसेन्द्रस्य विहारभूमिं सम्प्रेक्ष्य सञ्चिन्त्य च राजपुत्रौ परं विषादं समुपा इत्याशे श्रीमद् रामायणे वाल्मीकिये आदि काव्ये युद्धकाण्डे अष्टचत्वारिंशह सर्गः